धर्माणि जिंगिरे छंदासि जिंगिरे तस्माद् यजुस्तस्मादजायत तस्मादश्व अजायन्त एके च भयादतः गावो जिंगिरे तस्मात् जाता अजावयम् तम यज्ञं बरीज प्रोक्षन् पुरुषं जातम् अग्रता तेन देवा अयजन्त साध्या ऋषयश्च ये यत्पुरुषं विदधु कतिदा विकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः कुरु तदस्य यद्वैश्यः पदभ्यां शूद्रो अजायत चंद्रमा मनसज्जातो चक्षो सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगम् शीर्षद्यौ समवर्तत पदभ्यां भूमिर्दिशः तथा श्रोत्रान् अकल्पयन् यत्पुरुषेण अविशा देवा यज्ञमतन्वत वसन्तो सीसदाज्यं ग्रीष्म इद्मयि शरद्दविः सप्तस्यासन् परिदय त्रिसप्त समिदकृता देवा यद्यज्ञं तन्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन् ते नाकं महिमानः सचन्त यत्र पूर्वे साध्या सन्ति देवाः